व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते अस्मिन् महाभाष्यव्याख्याने। अन्याः साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य तत्रापि द्वितीयाह्निकस्य व्याख्यानं चलति। अद्य टिड्ढाणे द्वय सज दध्नय मात्रस् तय ठक ठय कय कोरपः इति सूत्रस्य पूर्वं व्याख्यानं भवति। एतस्य सूत्रस्य व्याख्यान विषये काशिकाकारः किं प्रतिपादयति तावत् पूर्वं विचार्यते। अनन्तरं तत्र महाभाष्यदृष्ट्या विचारः भविष्यति। एतत् सूत्रं यद्वर्तते अत्र काशिकाकारः एतस्य सूत्रस्य स्वरूपं किञ्चित् भिन्नं पठति। यद्यपि सूत्रकारः अथ च भाष्यकारः टिड्ढाणे द्वयसद् दध्नय मात्रस् तय ठक ठय कय कोरपः इति पठति, किन्तु काशिकाकारः टिड्ढाणे द्वयसद् दध्नय मात्रस् तय ठक ठय कय कोरप ख्यूनाम् एवं सूत्रं पठति। अत्र ख्युन् प्रत्ययस्यापि तत्र गणनां विदधाति। अजाद्यतष्टाप् इति सूत्रात् अत्र अतः इत्यनुवर्तते, अतः हि सर्वत्र अनुवर्तते, अतः उच्यते अत्र तत्सति संभवे विशेषणं भवति। तत् अर्थात् अतः इति सति संभवे अर्थात् यत्र संभवम् अस्ति तत्र तु भवति, यत्र संभवं नास्ति तत्र न भवति। अत्र अतएव अत्र सर्वत्र अनुवर्तते इत्युक्तवान्। क्वचित् तथा एतस्य अनुवृत्तिर्नापि भवति। एवं तत्र स्थल विशेषं वर्तते। यथा अत्र एवं भूतं तत्र यथा वनोरच इति सूत्रं वर्तते, तत्र एतस्य अनुवर्तनं न भवितुमर्हति। एवमेव बहुव्रीहे रूधसो ङीष् इत्यत्रापि न भवितुमर्हति। एवं संख्याव्यादेर् इतरतु भवितुमर्हेत्। एवं अन्यत्रापि एवं भूतानि सूत्राणि सन्ति यत्र एतस्य अनुवृत्तिर्न भवितुमर्हति। अतएव अत्र सति संभवे इत्युक्तं वर्तते। सति संभवे विशेषणं भवति। टिदादिभ्यः प्रातिपदिकेभ्यः स्त्रियां ङी प्रत्ययो भवति इति सूत्रार्थः। अर्थात् टित् प्रत्यय, ढ प्रत्यय, अण प्रत्यय, द्वयसद् दध्नस् मात्रस् तयप् ठक् ठय कय क्वरप् ख्युन् इति प्रत्ययः यत्र वर्तन्ते। एवं भूतः तादृश प्रत्ययान्तं यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् स्त्रियां ङी प्रत्ययः भवति इति सूत्रार्थः। एतत् सूत्रं टाप् प्रत्ययस्य अपवादः भवति। टित् विषय उदाहरणम् अत्र दत्तं काशिकाकारेण। कुरुचरी मद्रचरी। कुरुषु चरति इति कुरुचरी, मद्रेषु चरति इति मद्रचरी। अत्र चरेष्टा इति सूत्रेण टौ प्रत्ययः। अत्र कुरु उपपद चरधातोः, मद्र उपपद चरधातोः। कुरुचर इति शब्दात् मद्रचर शब्दात् टिदन्तात् अनेन ङीपि सति कुरुचरी मद्रचरी इति भवति। अत्र
एकः प्रश्नः उदेति, इह कस्मान्न भवति पचमान यजमान। अत्र तो पचमान यजमान इत्यत्र कथं न अत्र भवति? यतोहि पचमान यजमान इत्यत्र पच धातोः लट्लकारः अनन्तस्य स्थाने शानचि इति भवति। लटाशत्रु शानच प्रथमा समानाधिकरणे। तो यथा प्रत्ययत्व धर्मः शानचि प्रत्यये आयाति तथैव टित् प्रत्ययत्व धर्मः अत्र शानचि भवेत्। तेन यजमान शब्दः पचमान शब्दः यः शानच प्रत्ययान्तः वर्तते सः टित् अपि स्यात्। तेन टिति सति अत्र टित्वात् अत्रापि गीत् प्रत्ययः करणीयः। तेन पचमानी यजमानी इति रूपं स्यात्, पचमाना यजमान इति न भवति। तदा उच्यते अत्र यः लट् लकारः सः अनुबन्धद्वय विशिष्टः वर्तते, द्व्यनुबन्धकत्वात् लटः, अतः अत्र न भवति। पुनः अत्र उच्यते ल्युडादिषु कथं नहीं, लुट् प्रत्ययः अत्र भवति। यत्र कर्मणि लुट् वर्तते कर्णे लुट् वर्तते तत्र तु स्त्रीत्व विवक्षायां ङी प्रत्ययः भवितुमर्हति ल्युडादिषु। तदा उच्यते टित् कर्ण सामर्थ्यात् अत्र न भवति। इतरत्र हि टेरेत्वं फलम्। अत्र एतस्य फलं भिन्नं वर्तते। इतरत्र हि तु टेः एत्वं फलं वर्तते। पठिता विद्या इति अत्र न भवति। आगम टित्वम् अनित्वम्। अग्रे उच्यते आगम टित्वम्। यदा पठिता इत्यत्र इडागम वर्तते तेन टित्वं तस्य भवति। तो आगम टित्वम् अनिमित्तम्, आगम टित्वं तद् अनित्यं भवति, अतः अत्र न भवति। एवं ट्युट्युलौ तुट् च इति लिंगात्। अत्र प्रमाणं किं वर्तते? ट्युट्युलौ तुट् च। अत्र तुट् इत्यत्र यत् टित् करणं वर्तते तेन इदं जायते। ढ इत्यस्य उदाहरणं सौपर्णेयी वैनतेयी। अत्र ढ प्रत्ययः वर्तते, स्त्रीभ्यो ढक् इति सूत्रेण। निरनुबन्धकः ढ शब्दः स्त्रियां नास्ति इति निरनुबन्धक परिभाषा न प्रवर्तते। अर्थात यह ढ प्रत्ययः गृह्यते सः निरनुबन्धकः न। निरनुबन्धकेन सानुबन्धकस्य ग्रहणम् इति रीत्या निरनुबन्धकस्य ढ प्रत्ययस्य अत्र ग्रहणं न भवति। स्त्र्यर्थे तादृशस्य ढ प्रत्ययस्य तत्र अभावात् अतः ढ सुधा स्त्रियां न प्रयोगे। स्त्री ढक् इति सूत्रमेव वर्तते। ढक् प्रत्ययं विदधाति, अतः निरनुबन्धक परिभाषा अत्र न प्रवर्तते। अणे इत्यस्य उदाहरण वर्तते कुंभकारी नगरकारी। कुंभं करोति इति कुंभकारी कर्मणि इति प्रत्यांतः कुंभकार शब्दः नगरकार शब्दः, तस्मात् घीपि सति कुंभकारी नगरकारी इति भवति। एवं औपगवी इत्यत्र उपगोरपत्यं पुमान् उपगोरपत्यं स्त्री औपगवी। णेपि क्वचित् अणकृतं कार्यं भवति। अर्थात णे अणो प्रत्ययेपि क्वचित् अण संबंधी कार्य तेन चौरी तापसी इति भवति। क्वचित् नापि भवति तेन दंडा मौष्टा इत्यत्र भवति। अय इत्यस्य उदाव उत्सादिभ्यो इति अयं प्रत्यांतः औत्स शब्दः औदपान शब्दः। अत्रापि ङीपि सति औत्सी औदपानि इति भवति। सारंगृदवः इति पुनः अयः ग्रहणं जाति लक्षणं ङीषं बाधयितुम्। प्रश्नः भवति सारंगृदवाद्ययो ङीन् इत्यत्र अय प्रत्ययस्य ग्रहणं वर्तते। तेन अत्र ङीन् प्रत्ययः स्यात् औत्सी इत्यादौ औदपानि इत्यादौ।
कथम अत्र ङीत् प्रत्ययः इति प्रश्नः। तदा उच्यते सारङ्गवद्ययो ङीन् इत्यत्र यः अण् प्रत्ययः गृहीतः वर्तते सः जातेरविषयादयोपधात् इति सूत्रेण प्राप्तस्य जातिलक्षणस्य ङीषः बाधनाय वर्तते। अतः तत्र कश्चन दोषः नास्ति। द्वैसच् प्रत्ययस्य उदाहरणम् उरुद्वयसि जानुद्वयसि, दधनच् प्रत्ययस्य उदाहरणम् उरुदध्नि जानुदध्नि एवं मात्रच् इत्यस्य उर्मात्री जानुमात्री, तय प्रत्ययस्य पंचतई दशतई, ठक् प्रत्ययस्य आक्षिकी शालिकी की, ठय प्रत्ययस्य लावणिकी, ठक् ठयोर भेदेन ग्रहणं ठनादि निवृत्त्यर्थ। ठन प्रत्ययस्य ग्रहणं न स्यात्, अतएव ठक् ठय अनयोः पृथक्तया ग्रहणं वर्तते। कय प्रत्ययस्य उदाहरणं यादृशी तादृशी, क्वर प्रत्ययस्य इत्वरी नश्वरी, ख्युन् प्रत्ययस्य उदाहरणं वर्तते अढ्यंकरणी शुभंकरणी एवं नयस्नीक तरुण तलुनानाम उपसंख्यानम इति वार्तिकम वर्तते। तो नय प्रत्ययान्तस्य उदाहरणं स्त्रैणी, स्नय प्रत्ययस्य उदाहरणं स्पौंसनी, ईकक प्रत्ययस्य उदाहरणं शाक्तिकी एवं याष्टिकी, तरुण शब्दः तरुण शब्द से तरुणी तलुनी एवं एतानि उदाहरणानि पृथक् पृथक्तया अत्र काशिकाकारेण दत्तानि सन्ति। अग्रे वयं भाष्यदृष्ट्या विचारयामः। भाष्ये तावत् ढ विषये पूर्वचिन्तनम् आयाति। यत्र ढ ग्रहणे सानुबन्धकस्य उपसंख्यानं करणीयम्। ढ विषये सानुबन्धकस्य तत्र ग्रहणं भवति, निरनुबन्धकस्य ग्रहणं भवति इति कथनीयम्। ढ ग्रहणे सानुबन्धकस्य उपसंख्यानं कर्तव्यम्। कारिकेयी हारिकेयी इत्यादि कारण तत्र विधानार्थम्। प्रश्नः भवति किं पुनः कारणं न सिद्ध्यति? कथयति अननुबन्धग्रहणे हि न सानुबन्धकस्य ग्रहणम् इति रीत्या अत्र ढक् इत्यस्य ग्रहणं न स्यात्, यतोहि ढक् इति प्रत्ययः सानुबन्धः वर्तते। अतः अननुबन्धकस्य ग्रहणे न सानुबन्धकस्य ग्रहणम् इत्यनेन तस्य निषेधः स्यात्। अननुबन्धग्रहणे हि न सानुबन्धकस्य ग्रहणं भवति, तेषा परिभाषा कर्तव्या। प्रश्नः भवति परिभाषा तु भवता दर्शिता, किन्तु एतस्याः परिभाषायाः कानि प्रयोजनानि भवन्ति? तदा उच्यते एतस्याः परिभाषायाः कानि प्रयोजनानि इत्युक्ते तव्यग्रहणे तव्यद्ग्रहणं मा भूत्। यदा तव्य प्रत्ययस्य ग्रहणं भवति तर्हि तव्य इति प्रत्ययः निरनुबन्धकः, तव्यत् इति प्रत्ययः सानुबन्धकः। तो तव्यग्रहणेन तव्यतः ग्रहणं न भवेत्। एतदर्थम् अत्र अननुबन्धग्रहणे सानुबन्धकस्य ग्रहणम् इति परिभाषा स्वीकरणीया इति एतस्य प्रयोजनं वर्तते। एवं दिवग्रहणेन दिविग्रहणं मा भूत्। दिवि इत्यस्य ग्रहणेन अत्र दिवु इत्यस्य ग्रहणं न भवेत्, एतदर्थमपि आवश्यकं वर्तते। अग्रे तत्र विचारः भवति ननु च इयमपि कर्तव्या तदनुबन्धग्रहणे अतदनुबन्धग्रहणं न। अर्थात यथा सानुबन्धक तत्र अननुबन्धग्रहणे न सानुबन्धकस्य ग्रहणम् इति परिभाषा वर्तते, तथा एक अपरापि तथैव परिभाषा वर्तते। तदनुबन्धग्रहणे अतदनुबन्धग्रहणं न, तदनुबन्धग्रहणे अतदनुबन्धकस्य ग्रहणं न भवति। एषा परिभाषा वर्तते, इयमपि परिभाषा करणीया भवति। तत्र प्रश्नः भवति अस्तु तर्हि एतस्याः तदनुबन्धग्रहणे अतदनुबन्धकस्य ग्रहणं न इत्येतस्याः परिभाषायाः कानि प्रयोजनानि सन्ति? तस्मिन् विषये उच्यते यत् यत् ग्रहणे ण्यत् ग्रहणं मा भूत्। यत्र यत् प्रत्ययः वर्तते तत्र यत् प्रत्ययेन यत् प्रत्ययस्यैव ग्रहणं स्यात्, तत्र ण्यत् प्रत्ययस्य ग्रहणं न स्यात्। यतोहि अत्र यत् इत्यत्र णानुबन्धः णकारानुबन्धः नास्ति, ण्यत् इत्यत्र णकारानुबन्धः वर्तते। अतः यत् ग्रहणे यतः एव ग्रहणं भवेत्, ण्यतः ग्रहणं न भवेत्। एवमेव अङ्ग्रहणे चङ्ग्रहणं मा भवेत्, यतो यथा अङ् इति ग्रहणं वर्तते। चङ् इत्यत्र
चकारस्य चुटु इति सूत्रेण इत्संज्ञायां लोपे कृते अंग अंग एव अवशिष्यते तेन अंग्रहणे चंगः इत्यपि ग्रहणं भूतमर्हेत् तत् एषा परिभाषा आयाति अतदनुबन्धग्रहणेन तदनुबन्धग्रहणेन अतदनुबन्धग्रहणेन अत्र अंग्रहणे अत्र अतदनुबन्धग्रहणं वर्तते तेन तदनुबन्धक चकारानुबन्ध विशिष्टं यत् अंग वर्तते तस्य ग्रहणेन भवति एवं अच ग्रहणेन णच ग्रहणं मा भूत् अच प्रत्ययो वर्तते णच प्रत्ययो वर्तते णच णकारापगमे तत्र अच एव अवशिष्यते तेन अच ग्रहणेन णचः अपि ग्रहणं भवेत् तदपि न करणीयम् एते द्वे परिभाषे कर्तव्ये प्रश्न भवति अनया रीत्या परिभाषा द्वयम् उपस्थितम् प्रथमा परिभाषा वर्तते अननुबन्धक ग्रहणे नसानुबन्धकस्य ग्रहणम् अपरा परिभाषा वर्तते तदनुबन्धक ग्रहणे अतदनुबन्धस्य ग्रहणं न अतः एते द्वे परिभाषे अत्र स्वीकरणीये इति प्रश्नः उदाहरणं प्रस्तौति भाष्यकारः कथयति एते द्वे परिभाषे न कर्तव्ये आचार्य प्रवृत्तिर्ज्ञापयति भवतः एते परिभाषे इति यदयं वामदेवाड्यड्यौ इति यतौ डितौ करोति अर्थात आचार्य प्रवृत्ति भवतः एते परिभाषे एते द्वे अपि परिभाषे स्वतः एव भवतः कथम वामदेवाड्यड्यौ इति यतौ डितौ करोति य प्रत्ययोपि यत् प्रत्ययोपि डितौ करोति अत्र कयटः डड्यौ इत्यत्र कथयति यस्य इति लोपेन वामदेव्यम् इति रूपे सिद्धे डित् करणं यतोश्चातदर्थे इत्यत्र ड्यतोर् ग्रहण निवारणार्थम् यस्येति लोपेन वामदेव्यम् इति रूपं सिद्धं भवति यतो हि यत्र य प्रत्यय यतौ इत्येव स्यात् यकारे प्रत्यये यकारादौ प्रत्यये परे भः संज्ञायां जातां यस्येति सूत्रेण अत्र वामदेव इत्यत्र वकार घटकस्य अकारस्य लोपे सति वामदेव्यं या वामदेव्यः इति रूपं स्यात् स्वयमेव पुनः अत्र डित्करणस्य आवश्यकता डित्करणं तु केवलम् अवश्यापिटेर्लोपार्थं वर्तते कथम अत्र डित्करणं वर्तते इति प्रश्नः अत्र डित्करणं यतोश्चातदर्थे इत्यत्र ड्यतोर्ग्रहण निवारणार्थम् एतद् वर्तते एवं चैतद्धित्वस्य प्रयोजनं भवति यद्देते परिभाषे भवतः तेन अत्र ड्यग्रहणेन ड्यतः ग्रहणं न भवति ड्यत् ग्रहणेन ड्यग्रहणं न भवति अनेन आयाते तेन वामदेव्यम् इत्यत्र अन्तोदात्तत्वं न भवति अपितु अव्ययपूर्वकसूत्रेण अत्र आद्युदात्ता जायते एवं समाधानं तत्र दत्तं वर्तते तत्र प्रश्नः भवति तत्तर्हि उपसंख्यानं कर्तव्यं वा अर्थात् अननुबन्धग्रहणेन न सानुबन्धकस्य ग्रहणम् इति विषये अत्र एषा परिभाषा करणीया वा इति प्रश्नः भवति उच्यते न कर्तव्यम् आनुबन्धकः ढ शब्दः स्त्रियां नास्ति इति कृत्वा सानुबन्धकस्य ग्रहणं विज्ञास्यते स्वयमेव तत्र भविष्यति प्रश्नः भवति ननु चायमस्ति शिलाया ढः शिलाया अत्र शिला शब्दात् ढः प्रत्ययः विधीयते अत्र शिला शब्दः स्त्री प्रत्ययान्तः तत्र ढ अपि स्यात् स्त्रियाम् उच्यते नैष स्त्रियां वर्तते अतः शिलाया ढः इति सूत्रं स्त्रियां न भवति अग्रे तत्र उच्यते सभायायः ढश्छन्दसि अत्र ढश्छन्दसि सूत्रं वर्तते सभायायः इत्यनेन सभेयः इति रूपं सिद्ध्यति अतः एतत् उदाहरणं भवितुम् अर्हते तदा उच्यते एषोऽपि न स्त्रियां वर्तते एषः प्रयोगः अपि स्त्रियां तादृशः न वर्तते किं कारणं तत्र साधुः इति वर्तते कथं च स्त्रीणां सभायां साध्भिः स्यात् सभायां साधुः सभेयः
सभेया इति भवति। अत्र स्त्री कथं सभायां साध्वी स्यात्, यतोहि अत्र शिलेव शिलेयम् इति नपुंसकलिंग एव शिले शब्दः स्वभावात् यज्ञसभायां विदुषामेव पुरुषाणां साधुत्वाधिकारात् अत्र भवतु बरति। साधुत्वस्य अधिकारः, स्त्रियः अधिकारः नास्ति। यद्यपि सभायां साधु इति ब्राह्मण पंक्तिः परिषद् वा संभवति स्त्रियः सभायां साधुत्वम् एवं तर्हि छन्दस्सभेय शब्दस्यैव एवं विधायां स्त्रियां प्रयोगाभावः, अतः अत्र तस्य कल्पना न करणीया भवति। एवं रूपेण अत्र समाधानं दत्तम्। अग्रे तत्र वार्तिकमस्ति अयग्रहणम् अनर्थकं तदन्ताद्धि विधानात्। अत्र अयग्रहणं सूत्रे अर्थात् टिड्ढणे सूत्रे यत् अयग्रहणं कृतं वर्तते तस्य आवश्यकता नास्ति। यतोहि अयन्ताद् ङीन् प्रत्ययस्य विधासारग्नवात् ञयो ङीन् इति सूत्रेण अत्र ङीन् प्रत्ययः भवति। तेनैव अत्र स्यात् अत्र अयग्रहणम् अनर्थकम्। तदन्ताद्धि ङीन् विधानात् तदन्तात् द्वयजन्तात् ङीन् प्रत्ययो विधीयते। एवं सारंगदेव ङीन् इति रूत्रेण अग्रे उच्यते न चास्ति विशेषः, अत्र कश्चन विशेषः नास्ति। अन्नन्तत्वात् अयन्तत्वात् ङीपो वा ङीनो वा तदेव रूपं स एव स्वरः। अर्थात् यदा ङीन् प्रत्ययः क्रियते तदापि आद्युदात्तता भवति, ङीप् प्रत्ययः क्रियते तदापि आद्युदात्तता भवति। कथं भवति एतस्मिन् विषये कैयटः प्रतिपादयति यत् सारङ्गाज्ञयो ङीन् इति इत्यनेन अयन्ताद् ङीन् विधानात् अयन्तात् ङीन् विधानम् अनर्थकं वर्तते। स्वरे विशेषाभावात् स्वरे तत्र कश्चन विशेषः नास्ति। अग्रे तावत् उच्यते एतस्मिन् विषये एव न चास्ति विशेषः अयन्तात् ङीपो वा ङीनो वा तदेव रूपं स्यात्। अत्र स्वरभेदोऽपि नास्ति, स्वरविशेषः वा अयन्तस्य आद्युदात् ङीप् ङीनि च आद्युदात्तत्वम्। अर्थात् यदा ङीप् प्रत्ययः भवति तदा ङीप् इति अनुदात्तौ सुप् इतौ इत्यनेन इ अत्र सुप् भवति। तर्हि तद्रिक्तानि तत्र तद्रिक्ताः सर्वेपि अचः अत्र उदात्ताः भवन्ति। एवं रूपेण अत्र परिकल्पनं जायते। तेन आद्युदात्तता उभयत्र सिद्ध्यते। न वा जात्यधिकारात् न वा अनर्थकम्, एतत् अनर्थकं नास्ति। किं कारणं? जात्यधिकारात्, अत्र जात्याः अधिकारः जातेः अधिकारः वर्तते, जातेरित्यत्र अनुवर्तते। अजात्यर्थः अयम् आरम्भः, अर्थात् सारङ्गवाद्यो ङीन् इत्यत्र जातिरविषयादयोपधात इति सूत्रात् तत्र जातेः अनुवृत्तिर्भवति। टिड्ढणे इति सूत्रम् अत्र जातिभिन्नस्य विषये वर्तते। न वा जात्यधिकारात्, अत्र जातेः अधिकारः नास्ति, तत्र जात्यधिकाराभावः जातेः तत्र अनुवर्तते। अजात्यर्थः अयम् आरम्भः औदपानि औत्सि इत्यत्र एतत् उदाहरणम् ऐ इति भवतः। एवं रूपेण तत्र अजात्यर्थः अयम् आरम्भः उदपानि औत्सि इत्यत्र अर्थात् टिड्ढणे इति सूत्रे अत एतदर्थमेव उक्तं यत् एवं भूतः यः शब्दः यः अयं प्रत्ययान्तः किन्तु जातिवाची नास्ति तत्रापि ङीपादिकार्यं स्यात्, एतदर्थम् अत्र उक्तं वर्तते। अनधिकारे पुंयोगादाख्यायां ङीन् प्रसङ्गः अननुवर्तमाने अत्र चेत् अत्र अनुवर्तनं न स्यात्। अनुवर्तमाने हि जातिग्रहणे पुंयोगादाख्यां विधि ङीन् प्रसज्ये वैदस्य स्त्रीवै यत्र ङीनः प्रसङ्गः स्यात्। यदि तर्हि निबन्धनमस्ति इदमेव वक्तव्यं तन्न वक्तव्यम्। यदि तर्हि अर्थस्य निबन्धनमस्ति अर्थात् एतस्मिन् अर्थेव एतद् भवतु एवं इदमेव वक्तव्यम् एतदेव कथनीयं तदा तन्न वक्तव्यं भवति।
तदपि अवश्यम वक्तव्यम अक्रियमाणे ही तस्मिन् वैदस्य भगनी वैधी परतज्जाति लक्षण गीश गीपम बाधेत गीन पुनः सति परत्वाद गीनम गीन गीशम बाधते अर्थात अत्र वैदस्य भगिनी इत्यादि अत्र वैदी भवति परत्वाद जाति लक्षण अत्र गीश प्रत्ययः गीपम प्रत्ययं बाधेत गीन पुनः सति तदा गीन प्रत्ययः भवति तदा परत्वाद गीन गीशम बाधते गीन प्रत्ययः गीशम प्रत्ययं बाधते ख्युन उपसंख्यानम ख्युन उपसंख्यानम कर्तव्यम आढ्यं करणे शुभं करणे ख्युन प्रत्ययः वर्तते तो ख्युन प्रत्यांतस्यापि अत्र स्त्रीत्वपेक्षायां ङी प्रत्ययः भवति एतदर्थम् अत्र ख्युन उपसंख्यानम् इति कथितं वर्तते अल्पमिदमुच्यते खुनः ख्युनः इति नय स्नैक ख्युस्तरुण तरुणाना उपसंख्यानम् नय स्नय ईकक ख्युन तरुण तलुन एतेषां प्रत्ययानाम् उपसंख्यानं करणीयम् नय इत्यस्य स्त्रैण इति शब्दः स्नय इति पौंस्निः ईकक इत्यस्य शाक्तिकी एवमेव याष्टिकी ख्युन प्रत्यांत आढ्यंकरणी शुभंकरणी तरुण तलुण शब्द इत्यस्य तरुणी तलुनी एते शब्दात् उदाहरणत्वेन प्रस्तुताः सन्ति एवं विवेचनम् अत्र वर्तते महाभाष्ये एतस्य सूत्रस्य अग्रे तावत् सूत्रं वर्तते ययश्च ययश्च इति सूत्रं किं करोति एतस्मिन् विषये काशिकाकारः वदति ङीप इत्येव ययन्तात् प्रातिपदिकात् स्त्रियां ङीप प्रत्ययः भवति यत् अयन्तं प्रातिपदिकं तस्मात् स्त्री देवते ङीप प्रत्ययस्य विधानं भवति यथा गार्गी गार्ग्यस्य अपत्या स्त्री गार्गी वात्स्यस्य अपत्या स्त्री वात्सी अत्र अपत्यार्थे अत्र वर्तते अत्र यह प्रत्यय एवं तत्र किं भवति अत्र अय प्रत्ययः भवति यय प्रत्ययः गर्गादिभ्यो यत्र गार्गी वात्सी इत्यत्र यदा ङीप् प्रत्ययः क्रियते तदा य इत्यस्य लोपे कृते सति गार्गी वात्सी इति भवति गार्गे भवा गार्गी मत्स्य भव मात्सी इत्यपत्यार्थेपि भवतु भव अर्थेपि भवतुमर्हति अपत्यग्रहणं कर्तव्यम् अपत्यग्रहणेव करणीयम् यत्र अपत्यार्थः नास्ति तत्र एतत् सूत्रं न प्रवर्तते इह मा भूत् द्वीपादनुसमुद्रं य द्वैप्या अत्र द्वीपे भवः द्वैप्यः अत्र भवार्थे अत्र वर्तते अपत्यार्थे नास्ति अतः अत्र स्थितरूपं द्वैप्या इत्येव जायते द्वैपे इति न भवति अत्र योग विभागः किमर्थः कृतः वर्तते योग विभागः उत्तरार्थः उत्तरसूत्रस्य सूत्राणां व्यवस्थायै सूत्रम् एवं अत्र एतस्मिन् सूत्रे तत्र विचारः सञ्जातः काशिका ग्रन्थे एवमेव विचारः एतस्मिन् सूत्रे वर्तते महाभाष्ये तावत् विचारितमस्ति आपत्यग्रहणं द्वीपाद् ययः प्रतिषेधार्थम् अत्र आपत्यग्रहणं कर्तव्यं द्वीपात् तथा द्वीप शब्दात् यय प्रत्ययः न भवेत् एतदर्थम् अत्र कथितं वर्तते आपत्यग्रहणं कर्तव्यं द्वीपात् ययः प्रतिषेधार्थं हिमवात् द्वैप्या अत्र द्वैपी इति न भवति द्वैपा इति यय प्रत्ययस्य तत्र हि वक्तव्यम् अत्र कथनीयं वा उच्यते न वक्तव्यम् अर्थात तस्य कथनस्य आवश्यकता नास्ति नैवं विज्ञायते कय क्वरपः यय इति अर्थात कय क्वरपः यय इति न विज्ञायते तर्हि किं विज्ञायते कय कर्पो अयश्चेति कय कर्पो अयश्चेति एव रूपेण अत्र यश्च इत्यस्यापि तत्रैव ग्रहणं क्रियते कय कर्पो अयश्चेति इति कथनीयः इति अयं संहिता पाठः आर्षः
तत्र गर्भादिभ्यो य इत्याकार प्रश्लेषात् अत्र अयच् इत्यस्य विधानं करणीयं भवति। सचेः अनुक्रमते एव रूपेण अत्र कयकर्पो अयश्चेति वक्तव्यं। नैव विज्ञाते कयकर्पः यत्र इति, अपितु कयकर्पः अयत्र, कयकर्पः यत्र एवं रूपेण अत्र परिकल्पना करणीया भवति। अयं संहिता पाठः आर्षः। अग्रे अत्र विचारः भवति कैयटपक्षतः। कैयटः कथयति अयं संहिता पाठः आर्षः तत्र गर्भादिभ्यो य इत्यत्र आकार प्रश्लेषात् अयच् विधीयते स च इह अनुक्रमिष् क्रियते अर्थात् तस्य अनुकरणं भवति। तत्र अकारः अनुनासिकः इति संज्ञकः इद विशेषणार्थः इति ययो नास्ति। तथा अत्र विचारः भवति तत्र अकारः अनुनासिकः इति संज्ञकः। तत्र अकारः यः वर्तते सः अनुनासिकः भवति, संज्ञा भवति। इह विशेषणार्थः इति यथो ययो ग्रहणाभावात्। अत्र किं जातम् अनेन? अत्र उच्यते अत्र अकारः अनुनासिकः इति संज्ञकः इह विशेषणार्थः इति ययः ग्रहणाभावात् द्वैप्य इति टाप् एव भवति। यस्कादिभ्यो गोत्रे ययोश्च इत्यत्रापि अकारस्य प्रश्लेषः करणीयः। तेन रूपेण एतस्य सूत्रस्य व्याख्यानं भाष्ये जातम्। अग्रे तावत् सूत्रमस्ति प्राचां स्फ तद्धितः। एतस्य सूत्रस्य व्याख्यानं कुर्वन् काशिकाकारः वदति यय इत्येव, अर्थात् प्राचां मते, प्राचां आचार्याणां मतेन यः एवं भूतः शब्दः ययन्तः वर्तते, यय प्रत्ययान्तः वर्तते, स्त्रियां च वर्तते, तत्र स्फ प्रत्ययः भवति। स च प्रत्ययः तद्धितः भवति, तद्धित इति संज्ञा भवति। स्फ इत्यत्र षकारः किमर्थः उच्यते? ङीषार्थः। षिद्गौरादिभ्यः सूत्रेण तत्र ङीष् प्रत्ययः भवति। प्रत्ययद्वयेन हि स्त्रीत्वं व्यज्यते। प्रश्नः भवति यत् ङीष् प्रत्ययेनैव स्त्रीत्वार्थः स्यात्, किमर्थम् अत्र तथा करणेन किं प्रयोजनं भवति इति प्रश्नः जायते। उच्यते प्रत्ययद्वयेन इह स्त्रीत्वं व्यज्यते, अर्थात् श्र प्रत्ययेन अश्व प्रत्ययेन अथ च ङीष् प्रत्ययेन उभाभ्यां प्रत्ययाभ्याम् अत्र स्त्रीत्वं व्यज्यते। तो तद्धित ग्रहणम् अत्र किमर्थम्? तो तद्धित ग्रहणम् अत्र प्रातिपदिक संज्ञार्थम्। अत्र चेत् अगर तद्धित संज्ञा एतस्य न भवेत् तर्हि प्रातिपदिक संज्ञा स्यात्। तद् संज्ञायां जातायां कृतद्धित समास सूत्रेण अत्र प्रातिपदिक संज्ञा जायते। तेन प्रातिपदिक संज्ञार्थम् गार्ग्याणि वात्स्यायनि अन्येषां गार्गी वात्स्य। अत्र सर्वत्र ग्रहणम् उत्तरसूत्रात् इह अपकृष्यते। अत्र सर्वत्र ग्रहणम् पूर्व उत्तरसूत्रात् इह अपकृष्यते। तत्र पूर्व उत्तरसूत्रं किमस्ति? सर्वत्र लोहितादिक तन्तेभ्यः। अत्र सर्वत्र इत्यस्य अनुकृष्णं क्रियते। तेन सर्वत्र ग्रहणम् उत्तरसूत्रात् इह अपकृष्यते। किमर्थं? बाधकबाधनार्थं, बाधकानां बाधः स्यात् एतदर्थम्। आवट्याच्चापं वक्ष्यति। आवट्यात् तो अत्र किम एतस्य तात्पर्यम् उच्यते यत् अत्र आवट्यश्चापं वक्ष्यति तमपि बाधित्वा प्राचांस्फ एव यथा स्यात् आवट्यायनि अन्य कश्चन भो एतदर्थम् अत्र तथा कृतमस्ति। अग्रे तावत् भाष्ये प्राचांस्फ तद्धितः इति सूत्रविषये कीदृशं चिन्तनं तावत् पश्यामः वयम्। भाष्यकारः एतस्मिन् विषये कथयति तत्र प्रश्नः एव भवति तद्धित विषये। प्राचांस्फात् तद्धितः इत्यर्थः तद्धित ग्रहणं किमर्थम्, तद्धित वचनं किमर्थम् इति प्रश्नः। एतस्य समाधानं वदति वार्तिककारः तद्धित वचनं
शितः प्रातिपदिकादिकारार्थम, प्रातिपदिकात् ईकारार्थम, अर्थात शित प्रत्ययान्तस्य यदा तद्धित इति संज्ञा भवति तदा प्रातिपदिक संज्ञा तस्य जाति कृत तद्धि समासात् सूत्रेण समास संज्ञायां जातायां अत्र शिदन्तात् प्रातिपदिकात् अत्र ङीष प्रत्ययः भवति षित् गौरादिभ्यश्च इति सूत्रेण तद्धित वचनं क्रियते। शितः प्रातिपदिकात् ईकारः यथा स्यात् नै तदस्य प्रयोजनं षित्करण सामर्थ्यादेव अत्र ईकारः भविष्यति। किमर्थं तत्र षित्करणेन उच्यते यथैव तर्हि षित्करण सामर्थ्यात् अप्रातिपदिकात् ईकारो भवति। यथा एतस्मिन् स्थले षित्करण सामर्थ्यात् अप्रातिपदिकात् तत्र ईकारः अनुनासिकः जायते, तथैव अत्रापि यथैव तर्हि षित्करण सामर्थ्यात् अप्रातिपदिकात् ईकारः भवति। एवं प्रातिपदिकात् इत्यस्य अनुवर्तन सामर्थ्यात् अशितोपि प्रातिपदिकात् अत्र ईकारः अर्थात् ङीष प्रत्ययः स्यात् न कश्चन दोषः अस्ति। अन्यत् प्रातिपदिकात् इत्यनुवृत्तौ प्रयोजनम् अर्थात एवं न स्यात् तर्हि प्रातिपदिकात् इत्यादि व्यर्थः स्यात् इति कश्चन चेत् ब्रूते तर्हि तस्मिन् विषये वक्तव्यम्। अत्र प्रातिपदिकात् इत्यस्य अनुवृत्तेः प्रयोजनं भिन्नं वर्तते। किं प्रयोजनं वर्तते? उत्तरार्थम्। अत इय इत्यादौ उत्तरार्थम् एतस्य प्रयोजनं वर्तते। उत्तरार्थम् अत इ दाक्षिः प्लाक्षिः अत्र एवं रूपेण एतस्य विषये समाधानं दत्तम्। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।